नारायणीयं दशकम् 96 सांत्रानंदा त्वं हि ब्रह्मैव साक्षात् परमुरु महिमन् नक्षराणामकारः तारो मन्त्रेषु राज्ञां मनुरसि मुनिषु त्वं ब्रुहुर्नारदोऽपि प्रह्लादो दानवानां पशुषु च सुरभिः बक्षिणां नैव देयो नागानामस्य नन्दः सुरसरितपि च श्रोदसां विश्वमूर्ते ब्रह्मण्यानां बलिस्त्वं क्रदुषु च जपय ज्ञोऽसि वीरेषु भर्तो भक्तानां मुत्तवस्त्वं बलमसि बलिनां दाम तेजस्विनां त्वं नास्यन्तस्त्वत्विभूतेः विगसददिशयं वस्तु सर्वं त्वमेव त्वं जीवस्त्वं प्रदानं यतिह भवतृते तन्न किञ्चित् प्रपञ्चे धर्मं वर्णाश्रमानां श्रुतिपदविहितं त्वत्परत्वेन भक्त्या कुर्वन्तोऽन्तर्विरागे विगसति शनगैः सन्त्यजन्तो लभन्ते सत्तास्फूर्तिप्रियत्वात् मगमगिलपदार्थेषु भिन्नेष्वभिन्नं निर्मूलं विश्वमूलं परममहमिति त्वद्विबोधं विशुद्धम् ज्ञानं कर्माभिभक्तिस्त्रिदयमिह भवत् प्रापकं तत्र धावत् निर्विण्णानामशेषे विषय इह भवेत् ज्ञानयोगेऽधिकारः सक्तानां कर्मयोगस्त्वयिः विनिहितो ये तु नात्यन्तसक्ताः नाप्यत्यन्तं विरक्तस्त्वयि च धृतरसाः भक्तियोगोह्यमीषाम् ज्ञानं त्वद्भक्तदां वा लघुसुकृतवशान् मर्त्यलोके लभन्ते तस्मात् तत्रैव जन्म स्पृहयति भगवन् नागको नारगो वा आविष्टं मां तु दैवात् भवजलनिधिभो दायिते मर्त्यदेहे त्वं कृत्वा कर्णधारं गुरुमनुगुण वादायिदस्तारयेताः अव्यक्तं मार्गयन्दः श्रुतिभिरभिनयैः केवलं ज्ञानलुप्ताः क्लिश्यन्ते दीवसिद्धिं बहुतरजनुषाम् अन्त एवाप्नुवन्ति दूरस्थः कर्मयोगो अभिज परमफले नन्वयं भक्तियोगः तामूलादेवहृत्य द्वरितमयि भवत् प्रापगो वर्तदां मे ज्ञानायैवादियत्नम् मुनिरभवत ते ब्रह्मतत्त्वं तृशृण्वन् गाढात्वत्पादभक्तिं शरणमयति यस्तस्य मुक्तिकराग्रे त्वद्ध्याने बीहतुल्या पुनरसुकरदा चित्तचाञ्जल्यहेतोः अभ्यासादाशु सख्यम् तदपि वशयितुं त्वत्कृपाचारुदाभ्यां निर्विन्नकर्ममार्गे खलु विषमदमे त्वत्कदातौ च गाढं जातश्रत्रोऽभिकामान् अयि भुवनपदे नैव शक्नोमि हातुं तद्भूयो निश्चयेन त्वयि निहितमनाः दोषबुद्ध्या भजस्तान् पुष्णीयां भक्तिमेव त्वयि हृदयकदे मंक्षुनङ्क्ष्यन्ति सङ्गाः।
कश्चित् क्लेशार्जितार्थ क्षय विमलमधीर् नुत्यमानो जनौकैः प्रागेवं प्राह विप्रो न खलु मम जनः कालकर्मग्रहा वा चेदो मे दुःखहेतुस्तदिह गुणगणम् भावयत् सर्वकारीति उक्त्वा शान्तो कदस्त्वां मम च गुरु विभो दातृषीं चित्तशान्तिम् ऐलेः प्राकुर्वशीं प्रत् यदि विवशमनाः सेवमानश्चिरं तां गाढं निर्वित्य भूयो युवति सुगमिदं शूत्रमे वेदि गायन् त्वद्भक्तिं प्राप्य पूर्णः सुगधरमचरत् त्वत्त्वदुत्तूदसङ्गं भक्तोत्तं संक्रिया मां भवनपुरपते हन्त मेरुन्धिरोगान् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।